कमललोचना सुवर्णाभरणभूषिता तुभ्यं दत्ता मया देव पत्नीरूपेण सुरता धर्मे च अर्थे च कामे च नातिचरामि ते वच इमा कन्यां प्रदास्यामि प्रीत्यर्थं प्रतिगृह्यता ॐ विष्णोः प्रसादसिद्ध्यर्थं कन्यादानं करिष्ये इमां कन्यां श्रीलक्ष्मी समामस्मै वराय समर्पयामि गृह्णामि सौभाग्याय भव भगो अर्यमा सविता पुरन्धिर्मह्यं त्वा ददातु ॐ रवणस्य मन्दोदरी यथा वसिष्ठस्य अरुन्धती नलस्य दमयन्ती चेत् तथा त्वं भव मे सदा यथा लक्ष्मीर्नारायणस्य यथा गौरीशङ्करस्य च यथा सीतारामचन्द्रस्य तथा त्वं भव मे सदा धर्मे च अर्थे च कामे च सहधर्मचारिणी भव सौभाग्यवती सदा भूत्वा मम जीवन सहायिनी सम्राज्ञी श्वशुरे भव सम्राज्ञी श्वश्रुवां भव ननन्दरी सम्राज्ञी भव सम्राज्ञी अधिदेवृषु